भी शत्रु आपसे सदैव दूर रहेगा, क्योंकि शत्रुओं से न दोस्ती अच्छी और न दुश्मनी, तो इससे अच्छा है कि शत्रु हमेशा दूर रहे। आज मैं इन्हीं दुष्ट शत्रुओं को सदैव अपने जीवन से दूर रखने के लिए भगवान गणेश जी का बहुत ही दिव्य मंत्र का उच्चारण पाठ करने जा रहा हूँ, जिस मंत्र का जाप करके या उच्चारण पाठ को श्रवण करके कोई भी भक्त अपने जीवन से सदैव सभी प्रकार के शत्रुओं को दूर रख सकते हैं। शत्रु चाहे जिस प्रजाति का हो, भूत प्रेत के रूप में, रोग के रूप में या फिर मानव के रूप में, सभी शत्रुओं को नाश करने वाले भगवान गणेश जी का ये मंत्र आपके जीवन से सभी बाधाओं को दूर करके सभी मनोकामनाओं को पूर्ण करने में बहुत ही प्रभावशाली साबित होगा। भक्तों, आप सही कर्म करते रहें और जब भी मौका मिले कुछ देर के लिए सभी चिंताओं से मुक्त होकर गणेश जी का ध्यान करते हुए जीवन भर शत्रु बाधा से मुक्त रखने और सभी मनोकामनाओं को पूर्ण करने की विनती गणेश जी से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। भगवान गणेश आपके जीवन को शत्रु बाधा से मुक्त करके सभी मनोकामनाओं को पूर्ण करना प्रारंभ कर देंगे। भक्तों, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्रसिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तुतमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। ॐ एकदन्ताय नमः। परमं धामं परमं ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नं करं शान्तं पुष्टं कान्तमनन्तकं सुरासुरेन्द्र सिद्धेन्द्रे अस्तु तमस्तोमि परात्परं सुरपद्मदिनेशं च गणेशं मङ्गलाय नमः। ॐ गं गणपतये शत्रुहन्ताय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। गणेश जी आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों।